ब्रह्मोवाच नौमीड्यते भ्रवपुषे तडिदम्बराय कुञ्जावतं सपरिपिच्छलसन्मुखाय वन्यस्रजे कवलवेत्रविशानवेनु लक्ष्मश्रिये मृदुपदे पशुपाङ्गजाय अस्यापि देव वपुषो मदनुग्रहस्य स्वेच्छामयस्य न तु भूतमयस्य कोऽपि नेषे महित्ववसितुं मनसान्तरेण साक्षात्तवैव किमुदात्मसुखानुभूते ज्ञाने प्रयासमुदपास्य नमन्त एव जीवन्ति सन्मुखरितां भवदीयवार्ताम् स्थाने स्थिताः श्रुतिगतां तनुवाङ्मनोभिर्ये प्रायशो जितजितोऽप्यसितैस्त्रिलोक्याम् श्रेयःश्रुतिं भक्तिमुदस्य ते विभो क्लिश्यन्ति ये केवलबोधलब्धये तेषामसौ क्लेशल एव शिष्यते नान्यद्यथा स्थूलतुषावघातिनाम् पुरेह भूमन् बहवोऽपि योगिनस्त्वदर्पितेहानि जकर्मलब्धया विबुध्यभक्त्यैव कथोपनीतया प्रपेन्दिरेञ्जोच्युतते गतिं पराम् तथापि भूमन्महिमा गुणस्य ते विबोधुमर्हत्यमलान्तरात्मभिः अविक्रियात् स्वानुभवादरूपतो ह्यनन्यबोध्यात्मदया न चान्यथा गुणात्मनस्तेऽपि गुणान् विमातुं हितावतीर्णस्य क ईशिरेस्य कालेन यैर्वा विमिताः सुकल्पैर्भूपांसवह्ये मिहिकाद्युभासा तत्तेऽनुकम्पां सुसमीक्षमाणो भुञ्जान एवात्मकृतं विपाकम् हृद्वाग्वपुर्भिर्विदधन्नमस्ते जीवेतयो मुक्तिपदे सदाय भाक् पश्येशमेनार्यमनन्त आद्ये परात्मनि त्वय्यपि मायिमायिनी मायां वितत्येक्षितुमात्मवैभवम् ह्यहं कियानैच्छमिवाचिरग्नौ अतः क्षमस्वाच्युत मे रजो भुवो ह्यजानतस्त्वत्पृथगीशमानिनः अजावलेपान्धतमोऽन्धचक्षुष एषोऽनुकम्प्यो मयि नाथवानिति क्वाहं तमो महदहं खचराग्निवार्भू संवेष्टिताण्डघटसप्तवितस्तिकाया क्वे दृग्विधा विगणिताण्डपरानुचर्या वाताध्वरोमविवरस्य च ते महित्वम् उत्क्षेपणं गर्भगतस्य पादयो किं कल्पते मातुरधोक्षजागसे किमस्ति नास्ति व्यपदेशभूषितम् तवास्ति कुक्षे कियदप्यनन्तः जगत्त्रयान्तोद्धधि सम्प्लवोदे नारायणस्योदरराभिलालात् विनिर्गतोऽजस्त्विति वाङ्न वै मृषा किन्त्वीश्वरत्वन्न विनिर्गतोऽस्मि नारायणस्त्वं न हि सर्वदेहिनाम् आत्मास्यधीक्षाखिललोकसाक्षी नारायणोऽगं नरभूजलायनात् तच्चापि सत्यं न तवैव माया तच्चेज्जलस्थं तव सज्जगद्वपु किं मे न दृष्टं भगवंस्तदैव किं वा सुदृष्टं हृदि मे तदैव किं नो सपत्येव पुनर्व्यदर्शी अत्रैव मायाधमनावतारे ह्यस्य प्रपञ्चस्य बहिस्फुटस्य कृत्स्नस्य चान्तर्जठरे जनन्या माया त्वमेव प्रकटीकृतं ते
यस्य कुक्षाविदं सर्वं सात्मं भाति यथा तथा तत्त्वय्यपीह तत्सर्वं किमिदं मायया विना। अद्यैव त्वधृतेस्य किं मम न ते माया त्वमादर्शितम्। एकोऽसि प्रथमं ततो व्रजसुहृद्वत्साः समस्ता अपि तावन्तोऽसि चतुर्भुजास्तदखिलैः साकं मयोपासितास्तावन्त्येव जगन्त्यभूस्तदमितं ब्रह्मा त्वयं शिष्यते। अजानतां त्वत्पदवीमनात्मन् ज्ञात्मात्मना भासि वितत्य मायाम् सृष्टाविवाहं जगतो विधान इव त्वमेषोऽन्त इव त्रिनेत्रः। सुरेषु तथैव नृष्वपि तिर्यक्षुयादस्वपि ते जनस्य जन्मा सतां दुर्मदनिग्रहाय प्रभो विधातः सदनुग्रहाय च। को वेति भूमन् भगवन् परात्मन् योगेश्वरोऽतिर्भवतस्त्रिलोक्यां क्व वा कथं वा कति वा कदेति विस्तारयन् क्रीडसि योगमायाम्। तस्मादिदं जगदशेषमसत्स्वरूपम् स्वप्नाभमस्तधिषणं पुरुदुःखदुःखम् त्वय्येव नित्यसुखबोधतनावनन्ते माया तवुद्यदपि सदिवावभाति। एकस्त्वमात्मा पुरुषः पुराणः सत्यः स्वयं ज्योतिरनन्त आद्यः नित्योऽक्षरोऽजस्रसुखो निरञ्जनः पूर्णो द्वयो मुक्त उपाधितो मृतः। एवं विधं त्वां सकलात्मनामपि स्वात्मानमात्मात्मतया विचक्षते गुर्वर्कलब्धोपनिषत्सु चक्षुषा ये ते तरन्तीव भवानृतां बुधिम्। आत्मानमेवात्मतया विजानतां तेनैव जातं निखिलं प्रपञ्चितं ज्ञानेन भूयोऽपि च तत्प्रलीयते रज्ज्वामहेर्भोगभवाभवौ यथा। अज्ञानसंज्ञौ भवबन्धमोक्षौ द्वौ नाम नान्यौ स्तर्तज्ञभावात् अजस्रचित्यात्मनि केवले परे विचार्यमाणे तरणाविवाहनि। त्वमात्मानं परं मत्वा परमात्मानमेव च आत्मा पुनर्बहिर्मृग्य अहो ज्ञजनताज्ञता। अन्तर्भवेनन्तभवन्तमेव ह्यतत्यजन्तो मृगयन्ति सन्तः असन्तमप्यन्तहिमन्तरेण सन्तं गुणं तं किमुयन्ति सन्तः। अथापि ते देवपदाम्बुजद्वय प्रसादलेशानुगृहीत एव हि जानाति तत्त्वं भगवन्महिम्नो न चान्य एकोऽपि चिरं विचिन्वन्। तदस्तु मे नाथ स भूरिभागो भवेद्रवाण्यत्र तु वातिरश्चाम् येनाहमेकोऽपि भवज्जनानां भूत्वा निषेवे तव पादपल्लवम्। अहोति धन्या व्रजगोरमन्यः स्तन्यामृतं पीतमतीव ते मुदा यासां विभो वत्सतरात्मजात्मना यत्तृप्तयेद्यापि न चालमध्वरा। अहो भाग्यं नन्दगोपव्रजौकसां यन्मित्रं परमानन्दं पूर्णं ब्रह्म सनातनम्। येषां तु भाग्यमहिमाच्युत तावदास्ताम् एकादशैव हि वयं बत भूरिभागा एतद्धृषीकचषकैरसकृत् पिबामः शर्वादयोऽङ्घ्रिउत जग्मध्वं मृतासवं ते।
तद्भूरि भाग्यम् इह जन्म किमप्यटव्याम् यद्गोकुलेऽपि गतमाङ्घ्रिरजोऽभिषेकान् यज्जीवितं तु निखिलं भगवान् मुकुन्दस् त्वत्यापि यत्पदरजश्रुतिमृग्यमेव येषां घोषनिवासिनामुत भवान् किं देवरातेति नश् चेतो विश्वफलात् फलं त्वदपरं कुत्राप्ययन्मुह्यति सद्वेषादिव पूतनापि सकुला त्वामेव देवा पिता यद्धामार्थसुहृत्प्रियात्मतनयः प्राणाशयास्त्वत्कृते तावद्रागादयस्तेन तावत्कारागृहं गृहं तावन्मोहोऽङ्घ्रिनिगतो यावत् कृष्ण न ते जनाः प्रपञ्चं निष्प्रपञ्चोऽपि विडम्बयसि भूतले प्रपन्नजनतानन्द सन्दोहं पथितुं प्रभो जानन्त एव जानन्तु किं बहूक्त्या न मे प्रभो मनसो वपुषो वाचो वैभवं तव गोचरः अनुजानीहि मां कृष्ण सर्वत्वं वेत्सि सर्वदृक् त्वमेव जगतां नाथो जगदेतत्तवार्पितम् श्रीकृष्ण वृष्णिकुलपुष्करजोषदायिन् क्ष्मानिर्जरद्विजपशूदधिवृद्धिकालिन् उद्धर्मशार्वरहरक्षितिराक्षसधृक् आकल्पमार्गमर्हन् भगवन् नमस्ते।